येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्माकं प्रकरणे यस्य च भावेन भावलक्षणम् इति सूत्रं साम्प्रतं चलति। तत्र तस्य विवरणमपि कृतम् अस्माभिः। यस्य च भावेन भावलक्षणम् इति, यस्य च भावेन भावलक्षणम् इति तस्य विवरणं समाप्तं। स विषयः अपि समाप्तः। तत्र यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी इति तदुक्तम्। गोषु दुह्यमानासु गतः इत्यपि उक्तम्। तदनन्तरं तत्र तावदेव तत्र तस्मिन् विषये तावद् विवरणं। तस्य उदाहरणं गोषु दुह्यमानासु गतः, बालेषु अधीयानेषु गतः इत्यादि उदाहरणानि वयं दृष्टवन्तः तत्र। इदानीं तस्मिन् विषये अग्रिमम् एकं वार्तिकमस्ति। अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इति एकं वार्तिकमस्ति तत्र। तत्रापि सतिसप्तमी विधायकम् उपपदविभक्तिविषयः अस्ति। किमस्ति वार्तिकम्? अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इति तत्र एकं वार्तिकमस्ति। इत्युक्ते तत्र सप्तमी स्यात् इत्यर्थः। तत्रापि अर्हाणां कर्तृत्वे तत्र एतस्मिन् विषये बालमनोरमायां विवरणं नास्ति। अस्तु, तत्र एवमस्ति। अर्हाणां कर्तृत्वे तत्र वस्तुतः चत्वारः विषयाः सन्ति। अर्हाणां कर्तृत्वम्, अनर्हाणाम् अकर्तृत्वम्, अर्हाणाम् अकर्तृत्वम्, अनर्हाणां कर्तृत्वम् इति वस्तुतः चत्वारः विषयाः। तदेव तद्वैपरीत्ये इति। अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे अर्हाणां तद्वैपरीत्ये, तद्वैपरीत्यं नाम अर्हाणाम् अकर्तृत्वे अनर्हाणां कर्तृत्वे इति चत्वारः विषयाः तत्र सन्ति। अर्हाणां कर्तृत्वम्, अनर्हाणाम् अकर्तृत्वम्, अर्हाणाम् अकर्तृत्वम्, अनर्हाणां कर्तृत्वम् इति। तर्हि उभयोरपि अर्हाणां कर्तृत्वमपि भवति, अर्हाणाम् अकर्तृत्वमपि भवति, अनर्हाणां कर्तृत्वमपि भवति, अनर्हाणाम् अकर्तृत्वमपि भवति। एतत् एतावत्पर्यन्तं तस्य विवरणं तत्र विषयः अस्ति। अर्थात् अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च तत्र किं भवति? तस्मात् अन्वितात् शब्द अन्वितक्रियायाः तत्र तत्र सप्तमी विभक्ति भवति इति। तत्रापि तत्र किं भवति? तत्रापि एवम् अन्वितक्रियायाः तत्र किं भवति? सप्तमी विभक्ति भवति इति। यदा पूर्वं वयं दृष्टवन्तः खलु, तत्र यदा गोषु दुह्यमानासु इति, तत्रापि गोषु इति अन्वितक्रिया अस्ति। तत्र गोषु इति सप्तमी सति सप्तमी विभक्ति, दुह्यमानासु इति तस्य विशेषणं। तर्हि एवं भवति। यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी इति तत्र उक्तं। यस्य क्रियया क्रियान्तरं दर्शयति इति उक्तम्। अत्र गवां गो अस्ति। तत्र दुह्यमानक्रिया अस्ति। तत्र तेन तत्र सप्तमी विभक्ति भवति इति उक्तं। तद्वत् अत्रापि किं भवति? अर्हाणां कर्तृत्वं दर्शयति, अनर्हाणाम् अकर्तृत्वं दर्शयति, अर्हाणाम् अकर्तृत्वम्, अनन्तरम् अनर्हाणां कर्तृत्वम्। एतावत् सन्दर्भेषु क्रियायाः तत्र क्रियान्वितस्य किं भवति?
सप्तमी विभक्ति भवति इति अस्ति। उदाहरणेन तत् स्पष्टं भवति। यदा पश्यतु, सत्सु तरत्सु असन्तः आसते इति अस्ति। तत्र सत्सु सज्जनः, सज्जनाः, तत्र सत् इति सज्जनाः, तथा तत्र एवमस्ति, सत्सु सज्जनानां किं भवति, तरणं भवति, संसारसागरस्य तरणं भवति। परन्तु ये असज्जनाः दुर्जनाः ये भवन्ति ते तत्रैव तिष्ठन्ति इति तस्य वाक्यस्य आशयः। सत्सु तरत्सु असन्तः आसते इति वाक्यम्। अर्थात् सज्जनाः अग्रे अग्रे गच्छन्ति, सज्जनाः अग्रे अत्र सत्सु तरत्सु तरत् तरत् शब्दस्य तत्र प्रयोगः संसारसागरतरणं वा तादृशं किमपि अस्ति एव। सत्सु तरत्सु तत्र अग्रे गच्छन्ति, तत्र असज्जनाः तत्रैव तिष्ठन्ति। अत्र कर्ता अस्ति सज्जनः, सच्छब्दः अस्ति, अत्र कर्तृशब्दः सज्शब्दः। सः तरणार्थम् अर्हः च, अर्हाणां कर्तृत्वमस्ति तत्र। अर्थात् सज्जनः तरति, संसारसागरं तरति, सः तत्र अर्हः अस्ति। तत्र किम् उदाहरणमस्ति, अर्हाणां कर्तृत्वमस्ति, अर्हाणां कर्तृत्वं तत्र। सत्सु तरत्सु, कर्ता सत्, कर्ता सज्जनवाची सच्छब्दः, सः कर्तुं योग्यः, तरणार्थं योग्यः अस्ति। तत्र एवमस्ति, तर्हि तस्मात् तत्र एवं वाक्यं, तत्र एवं वाक्यप्रयोगः अस्ति, सत्सु तरत्सु असन्तः आसते इति। आसते इति क्रिया, आसते इति क्रिया। सत्सु तरत्सु तत्र असन्तः असत् इति, तत्र एक सर्वशब्दं वयं पश्यामः। सत् इति एककर्ता अस्ति, असत् इति एककर्ता अस्ति। सत्सु तरत्सु असन्तः आसते इति, अर्थात् सत् इति एककर्ता, सः तरणार्थं योग्यः। अपरः कः अस्ति, असत् इति एकः कर्ता, सः तरणार्थं योग्यः नास्ति, सः न तरति। किमर्थं, सः सत् नास्ति, अर्हाणां कर्तृत्वम् अत्र दर्शयति। तत्र कर्तृद्वयम्, अर्हाः अनर्हाः अथवा सन्तः असन्तः इति तत्र अस्ति। अर्हाणां कर्तृत्वम् अत्र दर्शयति। सत्सु तरत्सु असन्तः आसते इति। तर्हि तत्र असत् अर्हाणां कर्तृत्वे अनर्हाणां कर्तृत्वे तद्वैपरीत्ये च इति वार्तिकेन तत्र किं भवति, तत्र अर्हाणां कर्तृत्वे इति भागस्य प्रवृत्तिः अत्र भवति। सत्सु तरत्सु असन्तः आसते इत्यत्र किं भवति, प्रथमभागस्य प्रवृत्तिः भवति। अर्हाणां कर्तृत्वे सप्तमी इति भवति। अर्हाणां कर्तृत्वे सप्तमी इति कर्ता, तस्याः कर्तुः क्रिया, एतयोः द्वयोः अपि तत्र सप्तमी विभक्ति भवति। सत् इति सत्सु इति भवति, तरत् इत्यस्य तरन् इत्यस्य तरत्सु इति सप्तमी भवति। क्रियायाः अनन्तरं तस्य क्रियायाः अपि भवति कर्म सप्तमी विभक्ति, कर्तुः अपि सप्तमी विभक्ति। क्रिया इत्युक्ते क्रियाविशेषणम्, अत्र क्रियाविशेषणम् अस्ति खलु, तत्र शत्रन्तु प्रयोगः क्रियाविशेषणं, तस्याः अपि तत्र सप्तमी विभक्ति भवति। कारणम् अत्र अर्हाणां कर्तृत्वम् इति भागस्य तत्र समन्वयः। तर्हि तत्रापि तत्र पुनः द्वितीयम् उदाहरणं किमस्ति, असत्सु तिष्ठत्सु सन्तः तरन्ति इति किञ्चित् वाक्यं परिवर्तितमस्ति। तत्र कथमस्ति, असत्सु तिष्ठत्सु अर्थात् असज्जनाः दुर्जनाः तिष्ठन्ति, सज्जनाः गच्छन्ति। असत्सु तिष्ठत्सु सन्तः तरन्ति इति। तत्र किं, कस्य भागस्य उदाहरणमस्ति, अनर्हाणाम् अकर्तृत्वम्। अनर्हः दुर्जनः तरणार्थम् अनर्हः, तत्र किं दर्शयति, दुर्जनः तरणार्थम् अनर्हः, तस्मात् सस्य अकर्तृत्वं, सः न तरति, सन्तः तरन्ति, सन्तः तरन्ति, असन्तः न तरन्ति, ते तत्रैव तिष्ठन्ति। असत्सु तिष्ठत्सु सन्तः तरन्ति इति वाक्यम्। एतत् अनर्हाणाम् अकर्तृत्वम् इति अत्र विषयः। अनर्हाणाम् अकर्तृत्वम् इति अत्रत्य विषयः। तर्हि तत्र एवमस्ति, वाक्यद्वयम् अभवत्।
तत्रापि एवमस्ति अनर्हा तत्रापि क्रिया अस्ति तत्र प्रथमक्रिया प्रथमकर्ता अस्ति असत् इति कर्ता अस्ति असज्जनवाची असत् इति शब्दः तत्र कर्ता करणार्थम् अयोग्यः असत् करणस्य कर्ता अस्ति सत् अतः तत्र किं भवति कर्ता तत्र असत् अस्ति तस्य स्थितिक्रिया भवति करणक्रिया तस्य कर्ता सत् अस्ति तर्हि एवमस्ति अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये इत्यस्य द्वितीयः भागः अत्र भवति अनर्हाणाम् अकर्तृत्वे इति द्वितीयभागस्य अत्र अन्वयः भवति द्वितीयभागः अनर्हाणाम् अकर्तृत्वम् इति विषयः अत्र अर्थात् तत्र किमस्ति असज्जनाः न अर्हाः तस्मात् तेषां कर्तृत्वमपि नास्ति सन्तः तरन्ति तत्र कर्तृत्वमस्ति असन्तः न तरन्ति ते तत्रैव तिष्ठन्ति इत्यर्थः असत्सु तिष्ठत्सु सन्तः तरन्ति इति एतत् सामान्यलोकव्यवहारः परन्तु बहुशः विपरीतमपि दृश्यते दुष्टाः अग्रे अग्रे गच्छन्ति सज्जनाः बहुतः पृष्ठतः गच्छन्ति इत्यपि लोके दृश्यते तस्मादेव तद् वैपरीत्ये इति च अर्थात् किम् अर्हाणाम् अकर्तृत्वम् अनर्हाणां कर्तृत्वम् इति विषयः तत्र आयाति पश्यतु तद् वैपरीत्यम् इत्युक्ते किमस्ति अर्हाणाम् अकर्तृत्वे इति अस्ति अर्हाणाम् अकर्तृत्वे अनर्हाणां कर्तृत्वे इति तस्य उदाहरणं भवति तस्य वैपरीत्यं पश्यामः तत्सु तिष्ठत्सु असन्तः तरन्ति पश्यतु तत्सु तिष्ठत्सु असन्तः तरन्ति कथं सज्जनाः गन्तुं योग्याः परन्तु ते तत्रैव तिष्ठन्ति असन्तः तरन्ति इति तत्र तद्वैपरीत्यं तत्रापि एवमेवं सत्सु तिष्ठत्सु इति सप्तमी विभक्ति तत्र एवमस्ति सज्जनाः तिष्ठन्ति एव सज्जनानां गतिरेव न भवति दुर्जनानां महती गतिः भवति इति अस्ति कालिकाले तु तत् सर्वदा भवति तर्हि सज्जनाः तिष्ठन्ति अनन्तरं दुर्जनाः अग्रे गच्छन्ति इति तत्र सज्जनवाजी समानं तत् एतद् प्रतिवारं तद् वक्तव्यं नास्ति तत्र कर्ता कः इति तर्हि सत्सु तिष्ठत्सु तरन्ति इति क्रिया तस्याः कर्ता असत् अनन्तरं तस्य क्रिया एतयोः द्वयोः तत्र असन्तः तरन्ति इति अस्ति तर्हि सत्शब्दात् तत्र अर्हाणाम् अकर्तृत्वे इति प्रवृत्तिः भवति तत्र अर्हाणाम् अकर्तृत्वे इति प्रवृत्तिः भवति एकनिमेषः तत्र एवं तत्र अस्ति किम् उक्तं तत्र सत्सु तिष्ठत्सु सत्सु तिष्ठत्सु किं भवति असन्तः तरन्ति इति उक्तम् अस्माभिः तदनन्तरम् अन्तिममस्ति तत्र किमस्ति तत्र असत्सु तरत्सु सन्तः तिष्ठन्ति इति तत्र असत्सु तरत्सु सन्तः वाक्यस्य अर्थः समानः परन्तु केवलं तत्र वाक्ये परिवर्तनम् अस्ति तत्र शाब्दबोधे भेदः अस्ति तर्हि असत्सु तरत्सु सन्तः तिष्ठन्ति पूर्ववाक्ये सत्सु तिष्ठत्सु असन्तः तरन्ति इति आसीत् अत्र किं भवति अत्र असत्सु तरत्सु सन्तः तिष्ठन्ति इति भवति तत्र वाक्ये तर्हि एवं तत्र अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च सप्तमी इति वार्तिकस्य अर्थः
अत्र सत्सु अर्हाणां कर्तृत्वे इत्यस्य उदाहरणं तत्र सत्सु तरत्सु इति सप्तमी प्रथमवाक्यं सत्सु तरत्सु असन्तः आसते इत्यत्र सत्सु तरत्सु इति सप्तमी अनेन वार्तिकेन तस्य प्रथमांशेन तस्य द्वितीयभागः अनर्हाणाम् अकर्तृत्वम् इति असत्सु तिष्ठत्सु सन्तः तरन्ति इत्यत्र असत्सु तिष्ठत्सु इति सप्तमी तदनन्तरं सत्सु तिष्ठत्सु असन्तः तरन्ति इत्यत्र तद्वैपरीत्यम् अर्थात् तत्र प्रथमवाक्ये अर्हाणाम् अकर्तृत्वम् अर्थात् अर्हाः सज्जनाः ते गन्तुं ते अग्रे नेतुं शक्नुवन्ति परन्तु तेषाम् अकर्तृत्वं सत्सु तिष्ठत्सु ते तिष्ठन्ति असन्तः तरन्ति तृतीयं वाक्य चतुर्थं वाक्यमस्ति तत्र किमस्ति अनर्हाणां कर्तृत्वम् अनर्हाणां कर्तृत्वं तत्र कथम् असज्जनाः गन्तुं योग्याः नाग्रे परन्तु ते गच्छन्ति असत्सु तरत्सु सन्तः किं कुर्वन्ति तत्रैव तिष्ठन्ति इति अर्थात् एवं वाक्यं तर्हि तत्र चतुर्थः अंशः तर्हि अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे अर्हाणाम् अकर्तृत्वे अनर्हाणां कर्तृत्वे इति तत्र एवं चत्वारः विषयाः अत्र चर्चिताः सन्ति एवं तत्र प्रयोगः भवति तर्हि एवम् एतेन सह यस्य च भावेन भावलक्षणम् इति तत्र सूत्रं तत्र सम्पन्नं तावदेव तत्र वक्तव्यमस्ति अग्रिमं सूत्रम् अस्माभिः द्रष्टव्यम् अस्ति इदानीम् एतस्य विवरणं जातम् अग्रिमं सूत्रमस्ति तत्र एकक्षणम् पश्यामः तत्र पश्यतु एतदेकम् उदाहरणं तत्र अस्ति एतेन वयम् एतस्य आरम्भं कुर्मः आयुर्नश्यति पश्यतां प्रतिदिनम् इति एकम् उदाहरणं धनं जहार पश्यतां पश्यत्सु इति अपरमेकम् उदाहरणम् एकवाक्यद्वयं पश्यतु अत्र आयुर्नश्यति पश्यताम् अथवा पश्यत्सु इति तत्र एकत्र षष्ठी अस्ति अत्र सप्तमी अस्ति एतदेव एतद् दृष्ट्वा अवगन्तुं शक्यते अत्र विकल्पेन षष्ठी विधायक विषयः अत्र अथवा सप्तमी उभयमपि अस्ति वैकल्पिकमिति तत्र धनं जहार पश्यतां पश्यत्सु यदा वयं पश्यन् कोऽपि धनं चौरणं कृत्वा गतवान् पिक् पाकेट् इत्यादिकं वदति तादृशं यदा पश्यन्नेव धनं जहार इति वाक्यद्वयं तत्र एतस्य वाक्यद्वयस्य विवरणं तत्र पश्यतु तदर्थं तत्र सूत्रमस्ति पश्यतु अत्र षष्ठी च अनादरे इति तत्र अत्र किं भवति अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः इति अस्ति न आदरः अनादरः षष्ठी च अनादरे इति द्विपदं षष्ठी च अनादरे इति त्रिपदं सूत्रम् अत्र किमस्ति न आदरः अनादरः तस्मिन् इति अनादरे इति अस्ति तत्र पुनः षष्ठी प्रथम तत्र तस्मिन् इति अनादरे इति अस्ति षष्ठी इति तत्र किमस्ति प्रथमा एकवचनं च इति अव्ययं तदनन्तरम् अनादरे इति सप्तमी एकवचनं यस्य च भावेन भावलक्षणम् इति सूत्रात् तत्र भावलक्षणम् इति तत्र अन्यदपि अनुवर्तते तत्र यस्य च भावेन भावलक्षणम् इति स विषयः समानः एव सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इति च अनुवर्तते सप्तमी इति च अनुवर्तते अत्रापि एवमस्ति यस्य क्रिये भावेन यस्य भावेन तत्र किं भवति यस्य क्रियया क्रियान्तरं लक्ष्यते यस्य क्रियया क्रियान्तरं लक्ष्यते तत्र किं भवति तत्र यस्य क्रियया क्रियान्तरं लक्ष्यते तत्र अनादराधिक्ये भावलक्षणे तदेव उक्तम् अनादराधिक्यं तत्र दर्शयति भावलक्षणे षष्ठी सप्तम्यौ स्तः अनादराधिक्ये भावलक्षणे षष्ठी सप्तम्यौ स्तः विवरणं पश्यामः अनादरे गम्यमाने अर्थात् अनादर आदरः नास्ति किञ्चित्
एवमेव सामान्यव्यवहारः बहु एवम् एवं किं वदामः वयं तत्र महत्त्वं नास्ति तस्य तदेव अनादरत्वम् इति अनादरत्वस्य आशयः एवमस्ति तत्र किमस्ति तत्र अनादरार्थः अधिकतया गम्यमानः भवति तत्र यदा आदरयुक्तता नास्ति यत्र तदेव अनादरः इति तर्हि अनादरे गम्यमाने तत्रापि ज्ञापकक्रिया ज्ञाप्यक्रिया इति भवति यत्र ज्ञापकक्रियाश्रयः ज्ञापकक्रियायाः आश्रयात् किं भवति षष्ठी विभक्ति भवितुमर्हति अथवा सप्तमी विभक्ति भवितुमर्हति एतत् पूर्वमपि वयं पूर्वं तु सप्तमी विभक्ति ज्ञापकक्रियायाः आश्रयात् सप्तमी विभक्तिं कृतवन्तः यदा गोषु दुह्यमानासु तत्र ज्ञापकक्रिया अस्ति दोहनक्रिया दोहनक्रियायाः आश्रयः अस्ति गौ तस्मात् ज्ञापकक्रिया आश्रयात् तत्र वयं सप्तमी विभक्तिं कृतवन्तः बालेषु अधीयानेषु गतः इति वयं दृष्टवन्तः तत्रापि ज्ञाप्यक्रिया गमनक्रिया ज्ञापकक्रिया अध्ययनक्रिया ज्ञापकक्रियायाः आश्रयः बालाः तस्मात् बालाः इत्यस्मात् सप्तमी विभक्ति तस्य विशेषणमस्ति तत्र अधीयानेषु इति तत्रापि सप्तमी विभक्ति गोषु दुह्यमानासु इत्यत्रापि अत्रापि एवमेवमस्ति अनादरे गम्यमाने ज्ञापकक्रियाश्रयात् षष्ठी सप्तम्यौ भवतः इति तत्र पश्यतु यस्य च भावेन इति सूत्रे यद् विवरणं दत्तं तत्सर्वम् अत्रापि किं भवति तत्सर्वम् अत्रापि भवति अर्थात् यस्य च भावेन भावलक्षणम् इति तत्सर्वम् अत्रापि अनुसन्धेयम् अनादरः केवलं प्रतीयते इति विशेषः एतस्य अनादरः प्रतीयते इति एतस्य विशेषः तत्र एवमस्ति पश्यतु पश्यतः जनान् अनादृत्य आयुः नष्टं भवत्येव इत्यर्थः आयुः कस्यापि आदरं न करोति यदा आयुः समये गच्छत्येव तत्र कोऽपि आदरः नास्ति अरे एषः सज्जनः महान् पुरुषः अस्ति तर्हि आयुः किञ्चित् कालम् अधिकं तिष्ठतु इति तु न भवति तत् किमपि वा भवतु आयुः तु गच्छत्येव तदेव पश्यतः जनान् अनादृत्य आयुर्नश्यति पश्यतां प्रतिदिनम् इत्यस्य आशयः कः पश्यतः जनान् अनादृत्य आयुः नष्टं भवति इत्येव अर्थः अत्र पश्यतु पश्यतो जनान् अनादृत्य धनम् अपजहार इति तृतीयस्य अर्थः तत्र जनाः पश्यन्तः आसन् परन्तु तत् सर्वम् अनादृत्य धनं किम् अभवत् तस्य चौर्यं कृतम् इत्यस्य इत्यर्थः अत्र किम् अस्ति अत्र अनादरः प्रतीयते इति केवलम् अन्य सर्वं समानमस्ति परन्तु अत्र किञ्चित् अनादरः प्रतीयते इति एतस्य वाक्यस्य आशयः तत्र एवमस्ति तत्र पश्यतु एवमेव तस्य अस्माकं पुस्तके अपरम् एकम् उदाहरणमस्ति तद् एतदस्ति पश्यतु अत्र रुदति रुततो वा प्रव्राजीत् इति अस्ति अत्र रुदति इति सप्तमी रुततः इति तत्र किं षष्ठी विभक्ति भवति अत्र पश्यतु रुदन्तं पुत्रकलत्रादिकम् अनादृत्य एकः सन्न्यस्तवान् इत्यर्थः एवं एकः सन्यासं स्वीकृतवान् सन्यासं तस्य पुत्रः कलत्रादिकं सर्वे सन्ति ते सर्वे उक्तवन्तः हे भवान् अस्मान् त्यक्त्वा न गच्छतु इति परन्तु सः किं कृतवान् सः चिन्तितवान् न अहं गच्छामि इति सः किं कृतवान् सः सन्न्यस्तवान् इत्यर्थः तर्हि तत्र अनादरः प्रतीयते तत्र किमस्ति रुदन्तं पुत्रादिकम् अनादृत्य सन्न्यस्तवान् इत्यर्थः रुदति रुततः तत्र प्रश्नः एवमस्ति कदा सन्न्यस्तवान् इति प्रश्नः कदा सन्न्यस्तवान् इति प्रश्ने उत्तरमिदम् अत्र लक्षकत्वं षष्ठी सप्तम्योः अर्थः अनादरविशिष्टं प्रव्रजनं धात्वर्थः अत्रापि अनादरः अस्ति तत्र किमस्ति षष्ठी सप्तम्यौ तात्पर्यग्राह्ये तत्र षष्ठी विभक्ति वा सप्तमी विभक्ति तत्र अनादर तात्पर्यं दर्शयति अत्र अनादरस्य लक्षकक्रियाश्रय पुत्रादि विषयः कस्य उपरि अनादरः पुत्रादीनां विषये अनादरः तत्र तदेव अस्ति अनादरस्य लक्षकक्रियाश्रय पुत्रादि विषयः लक्षकक्रिया का अस्ति लक्षकक्रिया रोदनक्रिया तस्य आश्रयः पुत्रादि तर्हि तत्र पुत्रादि अस्ति तत्र
वर्तमान रोदनक्रिया विशिष्ट पुत्रादिज्ञाप्यं प्रव्रजनम् इति शाब्दबोधः। शाब्दबोधः कथं भवति? वर्तमान रोदनक्रिया विशिष्ट पुत्रादिज्ञाप्यं प्रव्रजनम् इत्यर्थः तस्य। वर्तमान तत्र एवमस्ति, तत्र ज्ञापकक्रिया अस्ति पुत्रादीनां रोदनं, ज्ञापकक्रियाश्रयः अस्ति पुत्रादयः, सत्यं खलु? पुत्रादयः तत्र किमस्ति? तस्य किं किं पुत्रादयः तत्र तस्य ज्ञापकक्रियाश्रयः। तर्हि एवमस्ति, रुदति रुदतः किं भवति? वा प्रव्राजीत्, रुदति रुदतः प्रव्राजीत् इति। रुदति तत्र पुत्रकलत्रादिगे इति करणीयं भवति। पुत्रकलत्रादिगे रुदति रुदति, तत्र रुदन्तं पुत्रादिकं दृष्ट्वा इति तस्य आशयः। तर्हि सूत्रार्थः स्पष्टः, उदाहरणमपि स्पष्टं। तत्र रुदति इति तस्य क्रियाविशेषणं, क्रियाज्ञापक आश्रयः, तस्मात् तत्र क्रियाज्ञापक आश्रयात् तत्र सप्तमी विभक्ति भवति। तस्य क्रियाविशेषणमस्ति इति कृत्वा तत्र ज्ञापकक्रियायाः तत्र विशेषणमस्ति इति कृत्वा रुदति अनन्तरं रुदतः इति सप्तमी। रुदति पुत्रकलत्रादिगे, रुदतः पुत्रकलत्रादिगस्य तत्र एवं तत्र किं प्रव्राजीत् इति तस्य उदाहरणस्य पूर्णविवरणमस्ति। एवं तत्र षष्ठी च तत्र अनादरे इति सूत्रम्। अनादराधिके भावलक्षणे षष्ठी सप्तम्यौ स्तः इति तत्र सूत्रार्थः। रुदति रुदतः वा प्रव्राजीत्, रुदन्तं पुत्रादिकम् अनादृत्य सन्न्यस्तवान् इति तस्य वाक्यस्य अर्थः। एवं तावत्पर्यन्तं तस्य विवरणम् अस्ति। तदनन्तरं तर्हि षष्ठी च अनादरे इति। अनादर विषयः समानः एव, अनादर आधिक्यं तत्र प्रतीयते इत्यर्थः। अनादर आधिक्यं प्रतीयते। अनादराधिक्यं प्रतीयते इति तत्र उक्त्वा तदनन्तरं वयम् इदानीं तस्य विषयविवरणं समाप्य अग्रे गच्छामः। तत्र अग्रिमं तत्र सूत्रमस्ति तत्र प्रव्राजकः इत्युक्ते परिव्राजकः इत्यर्थः, सन्न्यासी, सन्न्यासं। अग्रिमं सूत्रमस्ति तत्र स्वामी ईश्वराधिपति दायाद साक्षी प्रतिभू प्रसूतैश्च इति अग्रिमं सूत्रम्। वयम् अत्र पश्यामः। अत्र पश्यतु, सूत्रं पश्यतु। स्वामी ईश्वर अधिपति दायाद साक्षी प्रतिभू प्रसूतैः इति तृतीया बहुवचनं। तत्र स्वामी च ईश्वरश्च अधिपतिश्च दायादश्च साक्षी च प्रतिभूः च प्रसूतः च इति एतेषाम् इतरेतर योगद्वन्द्वः। स्वामी ईश्वराधिपति दायाद साक्षी प्रतिभू प्रसूताः इति तैः इति तत्र तृतीयान्तम् अव्ययम्। च इति तत्र तृतीयान्तशब्दः च इति अव्ययम्। एतैः इति योगे सप्तभिः योगे षष्ठी सप्तम्यौ स्तः इति तत्रापि अस्ति। तत्र एवमस्ति, अत्रापि अत्र उपपदसप्तमी विषयः भवति। अर्थात् एतेषां शब्दानां योगे केषां शब्दानां स्वामी ईश्वर अधिपति दायाद साक्षी प्रतिभू प्रसूतैः एतैः सह योगे तत्र किं भवति?
तत्र योगे षष्ठी विभक्ति भवति अथवा सप्तमी विभक्ति भवति। चकारग्रहणेन तत्र पश्यतु एतयोः द्वयोः अनुवृत्तिः अस्ति। षष्ठी च अनादरे इति सूत्र षष्ठी इति अनुवर्तते। तदनन्तरं सप्तमी तत्र सप्तम्यधिकरणे च इति सूत्रात् अनुवर्तते। तस्मादेव अनुवृत्तिद्वयं तत्र षष्ठी सप्तम्यौ वर्तते अनुवर्तते इत्यर्थः। स्वामी ईश्वर अधिपति दायाद साक्षिन् प्रतिभो प्रसूदेते योगे षष्ठी सप्तम्यौ विभक्ति भवतः इति तत्र विभक्तिद्वयं तत्र अस्ति। विभता विभवतः इति तस्य सूत्रस्य अर्थः। तत्र षष्ठी विभक्ति पर्याय तत्र षष्ठी विभक्ति पर्यायेण तत्र भवति इत्यर्थः। तत्र षष्ठी वा भवितुमर्हति सप्तमी वा भवितुमर्हति। यदा तत्र सप्तमी विभक्ति प्रकरणे बहुशः तत्र एवं पर्यायविधिः अस्ति, विकल्पविधिः अस्ति। अर्थात् षष्ठी अपि भवितुमर्हति सप्तमी अपि भवितुमर्हति, बहुशः तत्र तथा अस्ति। यदा पश्यामः तत्र एकैकस्य उदाहरणेन वयं दृष्ट्वा गच्छामः। तत्र प्रथमम् उदाहरणम् अस्ति। तत्र एतदस्ति एतैः सप्तभिः योगे षष्ठी सप्तम्यौ स्तः षष्ट्यामेव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनम्। अर्थात् इदं वाक्यं किमर्थम्? अत्र मूलतः षष्ठी प्राप्ता अस्ति, तस्य पुनः किमस्ति तत्र सम्बन्धसामान्येन तत्र षष्ठी विभक्ति अस्ति एव, तस्य पाक्षिकसप्तम्यर्थं वचनं। विकल्पेन तत्र षष्ठी भवति, तदर्थम् इदं वचनम् इति उक्तं। तत्र उदाहरणं पश्यतु। गवां स्वामी अथवा गोषु स्वामी इति। स्वामी इति शब्दस्य योगः तत्र यदा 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 गवां स्वामी इति तस्य यजमानः अर्थात् तस्य मालिक यदा यदा गवां स्वामी इत्यपि प्रयोगः अस्ति, गोषु स्वामी इत्यपि प्रयोगः अस्ति। तत्र पश्यतु स्वस्वामिभावसम्बन्धः अस्ति। स्वस्वामिभावसम्बन्धः अस्ति इति कृत्वा तत्र षष्ठीशेषे इति केवलं षष्ठी भवितुम् अर्हति। तं बाधित्वा अत्र किं भवति? अनेन सूत्रेण षष्ठी अनन्तरं सप्तमी इति पर्यायेण अत्र विधीयते। गवां स्वामी इति। गवां स्वामी इति तु भवत्येव षष्ठीशेषे इति, यदा राज्ञः पुरुषः इव स्वस्वामिभावसम्बन्धः। परन्तु स्वस्वामिभावसम्बन्धेन या षष्ठी भवति तां षष्ठीं बाधित्वा अत्र अनेन सूत्रेण षष्ठी सप्तम्यौ तत्र विधीयते, पर्यायविधिः इत्यर्थः। तत्र पश्यतु षष्ठी सप्तम्यौ स्तः इति। तस्य गवाम् इत्यपि प्रयोगः भवति षष्ठी विभक्तौ, सप्तमी पक्षे गोषु इत्यपि प्रयोगः भवति इति प्रयोगद्वयं तत्र। तदनन्तरं द्वितीयम् उदाहरणमस्ति। तत्र किमस्ति? गवाम् ईश्वरः अथवा गोषु ईश्वरः। गवाम् ईश्वरः इति एकं वाक्यम् अथवा गोषु ईश्वरः इति समानार्थः। स्वामी ईश्वरः तत्र समानार्थः। स्वस्वामिभावसम्बन्धः स्वस्वामिभावसम्बन्धः तेन कारणेन तत्र षष्ठीशेषे इति षष्ठी भवितुमर्हति। तं षष्ठी विभक्तिं बाधित्वा अनेन सूत्रेण पर्यायेण विधि। तत्र गवामीश्वरः गोषु ईश्वरः इति तत्र वाक्यद्वयम्। अपरमस्ति किमस्ति? अपरं तत्रापि एवमेवम् अस्ति। गवाम् अधिपतिः अथवा गोषु अधिपतिः इति समानार्थः। समानार्थः समानविषयः, विवरणस्य आवश्यकता नास्ति। अत्रापि एवं स्वस्वामिभावसम्बन्धः। सर्वत्र स्वस्वामिभावसम्बन्धः एव। तत्रापि तदपि वारं वारं वक्तव्यं नास्ति। गवां गोषु दायादः इति अपरम्। गवां गोषु दायादः अर्थात् किमस्ति? दायादः इत्युक्ते पितृसम्पत्ति कृते अधिकारी इत्यर्थः। यदा दायादः इत्युच्यते, यः पैतृकतया यत् प्राप्नोति तस्य हिस्सेदार् इति वदति हिन्दीभाषायां। यः तद् पैतृकवशात् यत् प्राप्तं तद् अनुभोक्तुं योग्यः इत्यर्थः। तदेव दायादः। गवां दायादः। अत्र दायादशब्दस्य योगेन अत्र किं भवति? स्वस्वामिभावसम्बन्धे प्राप्ता षष्ठी तं बाधित्वा स्वामीश्वराधिपति इति सूत्रेण तत्र किं भवति? तत्र षष्ठी भवति, सप्तमी च भवति, दायादः।
तदनन्तरं पुनः किमस्ति दायादः इति तत्र अस्ति तदेव तत्र एतत् सर्वं तत्र उक्तं षष्ट्यामेव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनं एतत् सर्वम् इदानीं समानमेव अस्ति तत्र अग्रे पुनः किमस्ति साक्षी साक्षी इति व्यवहारस्य साक्षी व्यवहारे साक्षी इति एकम् उदाहरणं तत्र पुस्तके तद् नास्ति साक्षी इत्यस्य उदाहरणं तत्र एकं वाक्यं वयं कुर्मः व्यवहारस्य साक्षी अर्थात् यत्र कुत्र क्रयविक्रयव्यवहारः भवति तस्य साक्षी इति व्यवहारे साक्षी इत्यपि प्रयोगः भवति व्यवहारस्य साक्षी इत्यपि प्रयोगः भवति व्यवहारे साक्षी व्यवहारस्य साक्षी तत्र एतत् एवं कदाचित् तत्र भवति गोसम्बन्धी इत्यर्थः गवां गोषु ईश्वरः गवां गोषु अधिपति गवां गोषु पुत्रादिभिर्गृहीतुं योग्यः पित्राद्यार्जितधनांशे दायः पश्यतु दायशब्दस्य विवरणम् अत्र दत्तमस्ति पुत्रादिभिः गृहीतुं योग्यः पित्राद्यार्जितधनांशः दायः तम् आदत्ते इति दायादः इति शब्दः आदश्चोपसर्गेदि आङ्वितौ उपसर्गग्रहणे सति अतएव निपातनात् कप्रत्ययान्तः शब्दः गोसम्बन्धि दायाद इत्यर्थः पित्रादि आर्जित गोसम्पत्ति अस्ति तद् धनांशः दायः तम् आदत्ते तस्वीकरोति इति कृत्वा तत्र एवमस्ति गवां च दाये अन्वयः एवं तत्र व्यवहारे साक्षी इति मया उक्तं तदनन्तरं किं साक्षी इत्यनन्तरं किमस्ति प्रतिभू इति शब्दः प्रतिभू इति अस्ति गवां गोषु प्रतिभूः प्रतिभूः इत्युक्ते यदा किमस्ति एकं दत्त्वा तद् अपरं स्वीकरोति इति तदेव प्रतिभू इत्यस्य अर्थः प्रतिभू इति यदा यदा यः अधिकारी भवति सः यदा यदा गावः भवन्ति तस्य कृते यत्किमपि धनादिकं स्वीकर्तुं तस्य अर्हता अस्ति तादृशः अस्ति प्रतिभू इति वदति यदा गवां कृते यदा गवां कृते द्रव्यादिकं प्राप्तुं यः अधिकारी सः तत्र प्रतिभू इत्युच्यते अत्र एतस्य विवरणम् अत्र अधिकं दत्तं नास्ति प्रतिभू इत्यस्य प्रसूत इत्यस्य अस्ति प्रतिभू इत्यस्य तत्र नास्ति अत्र पश्यामः अधिपति गोषु साक्षी गवां प्रतिभूः गोषु प्रतिभूतः इति तस्य अर्थः अत्र दत्तः अस्ति काशिकायां गोषु प्रतिभूतः प्रतिभूः इति तत्र दत्तमस्ति पुनः अधिकविवरणं तस्य नास्ति तस्मिन् विषये अस्तु तत्र अग्रिमशब्दः अस्ति गवां गोषु प्रसूतः इति अग्रिमं वाक्यं गवां गोषु प्रसूतः तदेक एवं एवं लिटररी इति प्रयोगः भवति एवं शब्दशः अर्थः न स्वीकरणीयः तस्य यदा गवां गोषु प्रसूतः इत्युक्ते गवां गणे प्रसूतः इत्यर्थः तस्य नास्ति गां गायेव अनुभवितुं जातः इत्यर्थः इति गायेव अनुभवितुं गोसम्बन्धी अनुभवार्थं यः प्राप्तवान् इति अनुभवः इति भोगः यदा तस्य गोद्वारा एव तस्य जीवनं सर्वम् अनुभवः इति सर्वं तदर्थं तदृशः कश्चन यदा अन्यथा गोगोष्ठे प्रसूतः इत्यर्थः नास्ति तस्य तस्य जन्म गोष्ठे अभवत् इति गवां प्रसूतः इति अर्थः नास्ति तस्य गोसम्पत्तिम् अनुभोक्तुं जातः इति अर्थः तस्य गोसम्पत्तिम् अनुभोक्तुं जातः इति तस्य अर्थः गवां प्रसूतः अथवा गोषु प्रसूतः इत्युक्ते अन्यथा न चिन्तनीयं गवां गणे गोष्ठे एकदिनं तस्य जन्म अभवत् इति तस्य अर्थः न स्वीकरणीयः तत्र गोसम्पत्तिम् अनुभोक्तुं जातः यदा इदानीं भवन्तः अत्र नागपुरे चेत् अत्र नागपुरे इति अहं वदामि अहम् उज्जयिन्याम् अस्मि अहं कदाचित् तद् विस्मरामि कुत्र उपविष्टः इति तर्हि तत्र नागपुरे चेत् तत्र हल्दीराम् इत्यादिकमस्ति तर्हि ते सर्वे किं भवन्ति किं वदामः गवां प्रसूतः दिन्शा
अथवा हल्दीराम इत्यादयः गवां प्रसूतः तेषां गृहे यः कोऽपि वा बालकः जायते ते सर्वे गवां प्रसूतः गोषु प्रसूतः गोसम्पत्ति अनुभोक्तुं तेषां भाग्यमस्ति इति तस्य आशयः यदा एवमस्ति तर्हि तत्र एवं तस्य विवरणमस्ति तावत् उक्त्वा तत्र पुनः तावदेव तत्र विवरणमस्ति स्वामीश्वराधिपति दायाद साक्षि प्रतिभू प्रसूतैश्च इति एतैः सप्तभिः योगे षष्ठी सप्तम्यौ स्तः इति अस्ति षष्ठ्यामेव प्राप्तायां पाक्षिक सप्तम्यर्थं पुनरेकवारं सूत्रार्थं पश्यामः एतैः सप्तभिः योगे षष्ठी सप्तम्यौ स्तः षष्ठ्यामेव प्राप्तायां पाक्षिक सप्तम्यर्थं वचनम् गवां गोषु वा स्वामी गवां गोषु वा प्रसूतः गा एव अनुभवितं जातः इति तत्र एतावत्पर्यन्तं तस्य विवरणमस्ति तदनन्तरं पुनः आयुक्तकुशलाभ्यां च सेवायाम् इति अग्रिमं सूत्रम् आयुक्तकुशलाभ्यां च सेवायाम् इति अस्ति अग्रिमं सूत्रं तत्र एवमस्ति आयुक्त कुशलाभ्याम इति शब्दः आयुक्त कुशलाभ्याम इत्युक्ते आयुक्तश्च कुशलं च कुशलश्च आयुक्तश्च कुशलश्च आयुक्तश्च कुशलश्च तयोः इतरेतरयोगद्वन्द्वः आयुक्त कुशलौ ताभ्याम् आयुक्त कुशलाभ्याम् इति अस्ति ताभ्याम् इति आयुक्त कुशलाभ्याम् आयुक्त कुशलाभ्याम् इति तृतीयान्तं च इति अव्ययम् आसेवायाम् इति सप्तम्यन्तं तत्र षष्ठी च नादरे इति सूत्रात् षष्ठी इति अनुवर्तते सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इति अनुवर्तते अहं पूर्वमेव उक्तवान् अत्रापि षष्ठी सप्तम्यौ पर्यायेण विधीयते षष्ठी सप्तम्यौ पर्यायेण विधीयते यदा अत्रापि सर्वत्र एवमस्ति अग्रेपि एतदस्ति एतश्च निर्धारणमिति अग्रिमं सूत्रमस्ति तत्रापि एवमेवमस्ति एतश्च निर्धारणमिति भवति तत्रापि बहुशः सप्तमी विभक्तौ एवं पर्यायविधिः अस्ति अत्र किमस्ति आयुक्तकुशलाभ्यां च आसेवायाम् इति षष्ठी सप्तम्यौ इति तत्र एवमस्ति तत्र आयुक्तः इत्युक्ते व्यापारितः इत्यर्थः आयुक्तः कस्मिंश्चित् कर्मणि व्यापारितः कुशलः इत्युक्ते निपुणः इत्यर्थः ताभ्यां योगे आयुक्तः अनन्तरं कुशलः तत्र आसेवायां गम्यमानायाम् आसेवायां गम्यमानायाम् इत्युक्ते तत्र कस्मिन्नपि कार्ये तत्परता अथवा एकनिष्ठता इति कुशलता इत्युक्ते एकनिष्ठता तत्र आयुक्तता इत्युक्ते तत्र किमस्ति तत्परता तस्मात् कस्मिन्नपि कार्ये तत्र तत्परता अथवा एकनिष्ठता तत्परता तदा एकनिष्ठता इति अर्थे आयुक्तशब्दः आयुक्तशब्दस्य वस्तुतः अर्थद्वयं तत्र अर्थात् आसेवा इत्युक्ते तत्परता अथवा एकनिष्ठता इत्यर्थः आयुक्तः इति शब्दस्य अर्थद्वयमस्ति आयुक्तः इत्यस्य अर्थद्वयमस्ति नियुक्तः इति अर्थात् कुत्रचित् नियुक्तः योजितः इत्यर्थः अथवा अल्पं रूपेण तत्र यः सम्बन्धितः इत्यर्थः आयुक्तः तत्र नियुक्त इत्यर्थे आयुक्त शब्दस्य प्रयोगः भवति अन्यत् तु एकमस्ति किञ्चित् सम्बन्धितः इति तत्र एकः अर्थः तत्र नियुक्तार्थस्य आयुक्तशब्दस्य ग्रहणमस्ति अत्र सूत्रे कस्य आयुक्तशब्दस्य नियुक्त इत्यर्थे यः आयुक्तशब्दः अस्ति तस्य ग्रहणम् कुशलः इत्यस्य कः अर्थः संलग्नः समर्थः चतुरः इत्यादि अर्थः कुशलशब्दस्य प्रसिद्धः
तर्हि एतयोः द्वयोः प्रयोगे आसेवायाम् अर्थे वर्तमाने अर्थात् कस्मिन्नपि कार्ये कस्मिन् आसेवायाम् इत्युक्ते एकनिष्ठता अथवा तत्परता तस्मिन् अर्थे गम्यमाने तदेव आसेवार्थे गम्यमाने इति कस्मिंश्चित् विषये तात्पर्यं रुचि एकनिष्ठता तस्मिन् अर्थे गम्यमाने तत्र किं भवति आयुक्त शब्दात् आयुक्त शब्दस्य योगे कुशल शब्दस्य योगे च तत्र किं भवति षष्ठी सप्तम्यौ पर्यायेण विधीयते अनेन सूत्रेण षष्ठी सप्तम्यौ पर्यायेण विधीयते तदेव तत्र तत्र आयुक्तः इत्युक्ते व्यापारितः इत्यर्थः आयुक्तः इत्युक्ते तत्र किमस्ति पश्यतु अत्र आभ्यां योगे इत्युक्ते आयुक्तकुशलाभ्यां योगे षष्ठी सप्तम्यौ स्तः तात्पर्ये अर्थे आसेवायाम् आसेवा इत्युक्ते तात्पर्यार्थः तात्पर्यमर्थः तत्र तत्परता एकनिष्ठता इत्यादि अर्थः तस्मिन् अर्थे गम्यमाने आयुक्तः नाम व्यापारितः इत्यर्थः आयुक्तशब्दस्य अर्थः व्यापारितः तत् अहम् उक्तवान् आयुक्तः नियुक्तः व्यापारितः इत्युक्ते नियुक्तः इत्यर्थः यदा पश्यतु हरिपूजने आयुक्तः हरिपूजने आयुक्तः इति तत्र वाक्यद्वयम् तत्र वाक्यद्वयमस्ति किं किमस्ति आयुक्तः हरिपूजने इति एकं वाक्यम् अत्र इत्युक्ते व्यापारितः नियुक्तः कस्मिन् विषये हरिपूजनाय नियुक्तः हरिपूजने इति एकं वाक्यम् तदनन्तरं तत्र एवमस्ति आयुक्तशब्दस्य योगेन अत्र सप्तमी एवमेव तत्र आयुक्तशब्दस्य योगेन तत्र किं भवति आयुक्तः तत्र कस्मिन् हरिपूजनस्य इति भवति हरिपूजनस्य इति एकं भवति हरिपूजनस्य इति भवति तत्र कः अर्थः एतस्य हरिपूजनाय सम्यक् स्थापितः नियुक्तः अस्ति कस्यचित् मन्दिरे भगवतः पूजनार्थं नियुक्तः इत्यर्थः तत्परतया करोति एकनिष्ठतया तत् कार्यं करोति इति तस्य आशयः बलेन न नियुक्तः परन्तु सः तत्परतया एकनिष्ठतया तत् कार्यं करोति इति व्यापारितः इति तस्य आशयः एवमेवम् अपरं वाक्यमस्ति कुशलः इति वाक्यमस्ति पश्यतु कुशलः इति सः कुशलः इति अस्ति कस्मिन् कुशलः हरिपूजने इति कुशलशब्दस्य योगे अपि सप्तमी अपि भवति तत्रापि कुशलः तत्र तत्र षष्ठी अपि भवति हरिपूजनस्य तत्र कुशलः सः हरिपूजनस्य कुशलः इत्यर्थः इत्युक्ते सः सम्यक् प्रकारेण हरिपूजनं कर्तुं जानाति समर्थः इत्यर्थः कुशलः इति हरिपूजने तत्र कुशलः इति तस्य आशयः तर्हि तत्र एवमस्ति आसेवायाम् इति किमर्थमस्ति आसेवायाम् इति किमर्थमिति अस्ति तत्र एकनिष्ठता तत्परता इति किमर्थमस्ति तत्र एवमस्ति सः अर्थः नास्ति चेत् ईषत् नियुक्तः इति तत्र स्वयं व्यापारितः इति नास्ति तर्हि तत्र यदा पश्यतु तत्र प्रत्युदाहरणमस्ति आयुक्तः गौः शकटे इति अस्ति अरे शकटे आयुक्तः अस्ति सः गौः वृषभः सः तत्र किं तस्य व्यापारः अस्ति तस्य किं तस्य एकनिष्ठता कुत्र अस्ति तत् किमपि नास्ति तद् बलेन तत्र योजितः बलेन तत् कार्यं करोति तत्र आसेवार्थः नास्ति इति कृत्वा तत्र आयुक्तः शकटे इति सप्तमी एव भवति तत्र तु षष्ठी विभक्ति न भवति तत्र केवलं तत्र आयुक्तः गौः शकटे इत्यस्य ईषत् युक्तः इत्यर्थः इत्युक्ते तत्र आसेवायाम् इत्यत्र एकनिष्ठता गम्यमाना अस्ति
इति आयुक्त अनन्तरं कुशलशब्दस्य भवति। अन्यथा केवलं सप्तमी एव भवति। अत्र आयुक्तः गौः शकटे इत्यत्र किं भवति, यदा यदा यानमस्ति, शकटमस्ति, वृषभशकटमस्ति, तत्र तत्र वृषभं तत्र योजयति, तत्र किमस्ति, तत्र तत्र केवलं तस्मिन् समये तत्र योजितः अस्ति, तस्य वस्तुतः एकनिष्ठता इति वा तत्र कोऽपि अर्थः तत्र नास्ति। तत् नास्ति इति कृत्वा तत्र षष्ठी विभक्ति न भवति। तत्र केवलं किं भवति, तत्र केवलं सप्तमी विभक्तिरेव तत्र भवति इति तस्य सूत्रस्य तस्य प्रत्युदाहरणस्य आशयः। तत्र पश्यतु, यदा आसेवायां किम् इति पृष्टं, तत्र आयुक्तः गौः शकटे, तस्य अर्थः ईषद्युक्तः इत्यर्थः। ईषद्युक्तः इत्यर्थः। आयुक्तः हरिपूजनविषये आयुक्तः प्रवर्तितः इत्यर्थः। एतत् सर्वं बालमनोरमायामस्ति, तत्र भवन्तः द्रष्टुं शक्नुवन्ति। गौः इति, तदनन्तरम् ईषद्युक्त इत्यर्थः। एतावत्पर्यन्तं तस्य विवरणमस्ति। तदनन्तरं यतश्च निर्धारणम् इति अस्ति, तत्र अग्रिमः विषयः। अहं पश्यामि, यतश्च निर्धारणम् इति सूत्रं वयम् अग्रिमे वर्गे पश्यामः। इदानीं वयम् अत्र तिष्ठामः, कारणं तत् किञ्चित् दीर्घविवरणं करणीयमस्ति, तस्य कृते किञ्चित् समयः अपि अपेक्षितः अस्ति। तस्मात् वयम् इदानीं तावत् समयः नास्ति, वयम् अत्र तिष्ठामः। श्वः एतस्य अग्रिमविषये वयं पश्यामः। शान्तिमन्त्रेण सर्वे भवन्तु सुखिनः। श्रीरामया सर्वे शान्ति शान्तिः। धन्यवाद। अस्तु, मिलामः। धन्यवाद महोदय। धन्यवाद महोदय। धन्यवादः।